अन्धस्य मे हृतविवेकमहाधनस्य अन्धस्य मे हृतविवेकमहाधनस्य अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः चोरैर्महाबलिभिः चोरैर्महाबलिभिरिन्द्रियनामधेयैनि मोहान्धकारकुहरे <वीद्रागारा> लक्ष्मीन्द्रसिंह मम देहि करावलम्बं लक्ष्मीन्द्रसिंह मम देहि करावलम्बं लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनि लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् मोहान्धकारकुहरे विनिपादितास्य मम देहि करावलम्बम् अनन्धस्य मे स्य चोरैर्महाबलिभिरिन्द्रियनामध्येयै मोहान्धकारकुहरे विनिपातितस्य लक्ष्मीन्द्रसिंह मम नृसिंहमम देहि करावलम्बम् प्रह्लाद नारद पराशर पुण्डरीका प्रह्लाद नारद पराशर पुण्डरीका व्यासादि भागवत पुङ्गवहृन्निवास व्यासादि भागवत पुङ्गवहृन् निवास व्यासादिभागवत पूङ्गवहृन् निवास भक्तानुरक्तपरिपालन पारिजात भक्तानुरक्तपरिपालन पारिजाता भक्तानुरक्तपरिपालन पारिजात भक्ता लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् लक्ष्मीन्दृसिंह मम देहि करावलम्बं लक्ष्मीन्दृसिंह मम देहि करावलम्बम् प्रह्लादनारदपराशरपुण्डरीक व्यासादिभागवत ह्लादनारद पराशरपुण्डरीका व्यासादिभागवत पुङ्गवहृन्निवास भक्तानुरक्तपरिपालन पारिजात लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् भक्तानुरक्त परिपालन परिजाता लक्ष्मीनृसिंह मम देहि प्रह्लाद नारद पराशर पराशरपुण्डरीक व्यासादिभागवत पुङ्गवहृन्निवास भक्तानुरक्

लक्ष्मीन्द्रसिंहचरणाब्जमधूरतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण स्तोत्रं कृतं शुभकरं भुविशङ्करेण स्तोत्रं कृतं शुभकरं भुविशङ्करेण ये तत् पठन्ति मनुजा हरिभक्तियुक्ता ये तत् पठन्ति मनुजा हरिभक्तियुक्ताः ये पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम् ते यान्ति तत्पदसरोजमखण्डरूपम् ते यान्ति तत् पदसरोजमखण्डरूपम् लक्ष्मीन्द्रसिंहचरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण लक्ष्मीन्द्रसिंहचरणाब्ज स्तोत्रं कृतं शुभकरं भुविशङ्करेण ये तत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम् ये तत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत् पदसरोजमखण्डरूपम् लक्ष्मीनृसिंहचरणाब्जमधुव्रतेन स्तोत्रम् घृतं शुभकरम् भूरिशङ्करेण ये तत्पठन्ति मनुजा हरिभक्तिरुक्ताः ते यान्ति तत् पदसरोजमखण्डरूपम् इति श्रीशङ्करभगवत्पूज्यपादविरचितं श्रीलक्ष्मीन्द्रसिंहकरावलम्बस्तोत्रम्